देवी महत्यं दुर्गा सप्तशती तृतीयोऽध्यायः। ध्यानम्। ॐ उद्याद्भानुसहस्रकान्तिम् अरुणक्षौमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटीं विद्यामभीतिम्बरम् हस्ताब्जैर्दधतीं त्रिनेत्रवक्तारविन्दश्रियं देवीं बद्धहिमांशुरत्नमकुटां वन्दे रविन्दस्थिताम्। ऋषि उवाच। निहन्यमानं तत्सैन्यम् अवलोक्य महासुरः सेनानीचुक्षुरः कोपात् ध्ययौ योद्धुमधाम्बिकाम्। स देवीं शरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरेः शृङ्गं तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलायैव शिरोत्करान् जगनातुरगान् बाणैरन्तारं चैव वाजिनाम् चिच्छेद च धनुः सज्जो ध्वजं चाति समुच्छ्रुतम् विव्यधा चैव गात्रेषु छिन्नधन्वानामासुगैः सच्छिन्नधन्वा विरधो हताश्वो हतसारथिः अभ्यधावत तां देवीं खड्गचर्मधरो सुरः सिंहमाहच्च खड्गेन तीक्ष्णधारेण मूर्धनि आजघना भुजे सव्ये देवीम् अव्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य फफलनृपनन्दन ततो जग्राह शूलं स कोपाद् अरुणलोचनः चिक्षेप च ततस्ततो भद्रकाल्या महासुरः जाज्वल्यमानं तेजोभिः रविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं स तथा तेन नीतं शूलं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ अजगामा गजारूढः क्षमरस्त्री दशार्दनः सोऽपि शक्तिं मुमोचाथ देव्यास्ताम् अम्बिकाद्रुतं हुङ्काराभिहन्तं भूमौ पातयामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुन्तरेऽम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्छैश् श्रीदशारिणा उद्यमानवो ततस्तवोतु तस्मान्नागान् महीं गतवो युयुधातेति संरौभौद् प्रहरै अतिदारुणैः ततो वेगात् खमुत्पत्य विपच्यत मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रचरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव कराळश्च निपातितः देवी क्रुद्धा गदापातैः चूर्णयामास चोद्धतम् भाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्यम् उग्रवीर्यं च तथैव च महाहनुम्
त्रिनेत्रा च त्रिशूलेन जगन परमेश्वरी बिडालस्यासिना कायात् पातयामास वैशिरः दुर्धरं दुर्मुखं चोभौ शरैर्निन्ये यमक्षयम् एवं संक्षियामाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् काञ्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितां चान्यान् शृङ्गाभ्यां च विदारिता वेगेन काञ्चिदपरान्नदेन भ्रमणेन च निःश्वास पवनेनान्यान् पातयामास भूतले निपाच्य प्रमदानि कमभ्यधावत सोऽसुरः सिंहं हन्तुं महादेव्याः कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यः क्षुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुच्छां चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेन हता चाब्दिभिः प्लवयामास सर्वतः धुतशृङ्गी विभिन्नाच्च खण्डं खण्डं यजुर्घनाः श्वासनिलस्थाः शतसो विपेतुर्नभसोचलाः इति क्रोधा समदात्मा मापतन्तं महासुरं दृष्ट्वा स चण्डिका कोपं तद्वाधया तदाकरोत् साक्षित्व्याप्तस्य वैपासं तं बबन्ध महासुरं तद्याजमहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत्सज्जो यावत्तस्याम्बिका शिरः चितन्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकैः तं खड्गचर्माण सार्धं ततः सोऽभून् महागजः करेण च महासिंहं तं च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरं कृन्तत ततो महासुरो भूयो महिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपोः पुनः पुनश्चैव जहासारुणलोचना ननर्धचासुरः सोऽपि बलवीर्यमदोद्धतः विशेषणाभ्यां च चिक्षेपचण्डिकां प्रतिभूधरान् सा च तान् पृहितां स्थेन चूर्णयन्ती शरोत्करैः उवाच तम् अधोद्धूत मुखरागकुलाक्षरं देव्योवाच गज्ज गज्ज क्षणं मूढा मधु यावत् पिबाम्यहं मया त्वं हतेऽत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैन मताडयत् ततः सोऽपि पादक्रान्तस्थया निजमुखात् ततः अर्धनिष्क्रान्त एवासी देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरच्छित्वा निपातितः ततो हाहाकृतं सर्वं
दैत्यसैन्यं ननासतत् प्रहर्षं च परं जुग्मुः सकला देवता गणाः तुष्टुवुष्टां सुरादेवीं सह दिवैर्महर्षिभिः जगुर्गन्धर्वपतयो ननृतुच्छाप्सारो गणः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायं समाप्तम्। आहुति ह्रीं जयन्ती सांगायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै श्रीमहालक्ष्म्यै लक्ष्मी बीजाधिष्ठायै महाहुतिं समर्पयामि। नमः स्वाहा।